आवहजातवेदो लक्ष्मीमनमभामिने यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणहम् अश्वपूर्वामृतमध्यामस्तिनाथं प्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषदां स्मितां हिरण्यः प्राकारामार्द्रान् वदन्तीं तृप्तां दर्पयन्तीं पद्मैश्चितां पद्मवर्णां तामिहोपक्वये श्रियं चन्द्रां प्रभासान्यदधां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां त्वां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानदन्तु मायान्तरायां भाग्याः लक्ष्मीः उभयदमां देवकीर्तिश्च मणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमूर्तिं ददातु मे क्षुप्तिमासामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहम् अभूतिमसमद्धिं च सर्वान् निर्नदविग्रहान् गन्धद्वारान्दरादर्शां नित्यपुष्टाङ्गरेषिणे ईश्वरेणं सर्वभूतानां